अस्मत् श्री गुरुचरणारविन्दाभ्यां नमो नमः। श्रीरामचन्द्रपरब्रह्मणे नमो नमः। चूडामणीकृतविधौ वलयीकृतवासितिः भवो भवतु भव्याय लैलाताण्डव पण्डितः। अस्माकं कारिका अस्ति खलु पारिमाण्डल्यभिन्नानां कारणत्वम् उदाहृतम् इति कारिका वर्तते। तत्र सन्देहः पारिमाण्डल्यादीनां कारणत्वं किमर्थं न स्वीकृतम्। पारिमाण्डल्यम् इत्युक्ते परितः मण्डलं वर्तुलाकारं वर्तते इति परिमण्डलं भवति, तस्य भावः पारिमण्डल्यम् इत्युक्ते परमाणुपरिमाणं भवति। आदिशब्देन मया एतत् महत्परिमाणमपि उक्तं खलु, अतीन्द्रियसामान्यं महत्परिमाणं विशेषः, एतत् सर्वमपि बोध्याः इति उक्तं खलु। तेषां कारणत्वं किमर्थं न स्वीकृतम् इति शङ्का। पारिमाण्डल्यम् अणुपरिमाणं कारणत्वं तद्भिन्नानां साधर्म्यं। पारिमाण्डल्यभिन्नानामेव साधर्म्यं पारिमाण्डल्येषु तेषां पारिमाण्डल्यादीनां कारणत्वं नास्ति इत्युक्तम्। अणुपरिमाणं तु न कस्यापि कारणम्, अणुपरिमाणं न कस्यापि कारणम् इति ग्रन्थकारेण उक्तं। वयं किं चिन्तयामः? अणुना परमाणुना खलु द्यणुकम् उत्पद्यते, द्यणुकेन खलु त्रस्रेणुः। तत्र महत्परिमाणम् अस्ति, जालसूर्यं मरीचिस्त्वं यद् दृश्यते कणः रजकणः, तस्य षष्ठमभागः तद्भवति इति उक्तं खलु। तत्र परमाणुः यदि कारणं न भवेत् द्यणुकस्य, कथं वक्तुं शक्यते? द्यणुकस्य कारणं नास्ति, तदा सृष्टिः कथम् उत्पद्यते? कारणं नास्ति इति शङ्का भवितुम् अर्हति। शङ्का तु भवेदेव, किन्तु ग्रन्थकारेण किम् उक्तम्? अणुपरिमाणं तु न कस्यापि कारणं। किमर्थं न कारणं? तद्धि समाधानं ददाति। तद्धि स्वाश्रय आरब्ध द्रव्यपरिमाणारम्भकं भवेत्, तच्च न सम्भवति। किं वदन्ति तत्र? कस्यापि कार्यस्य कारणम् अणुपरिमाणं न, अणुपरिमाणस्य अतीन्द्रियत्वात् स्वप्रत्यक्षं प्रति कारणता विरहम्। अणुपरिमाणम् अतीन्द्रियं खलु, अणुपरिमाणं द्रष्टुं न शक्यते केनापि, अतः प्रत्यक्षं न स्यात् इत्युक्ते अप्रत्यक्षं प्रत्यक्षं जनयति वा इत्युक्ते न इति अस्माकं न्याये उक्तमासीत्। अतः अणुपरिमाणस्य अतीन्द्रियत्वात् स्वप्रत्यक्षं प्रति कारणता नास्ति खलु। अणुपरिमाणं दृश्यते नास्ति, प्रत्यक्षता तत्र नास्ति। तदैव महत्त्वभिन्नम् अस्ति, अतएव खलु न दृश्यते। महत्त्वभिन्नत्वात् स्व आश्रयादिप्रत्यक्षे अणुम् आश्रित्य यदि अणुम् आश्रित्य वर्तन्ते चेत् तस्यापि स्वाश्रयादिप्रत्यक्षे अपि कारणता तत्र न वर्तते, तदैव नास्ति। अणुः परमाणुः नित्यम् इति उक्तं खलु, नित्यत्वात् च तत्र ध्वंसमपि न सम्भवति, तत्र कारणं कथं भवितुम् अर्हति? अतः प्रत्यक्षमपि नास्ति, स्वाश्रयादिप्रत्यक्षमपि न करोति, नित्यत्वात् ध्वंसमपि न करोति, यतः कारणता विरहात्। कारणं तत्र नास्ति, ध्वंसं प्रति अपि कारणता नास्ति, स्वप्रत्यक्षं प्रति अपि कारणता नास्ति। महत्त्वभिन्नत्वात् तत्र स्व आश्रयादिप्रत्यक्षे अपि कारणता नास्ति इति उक्तं। स्व आश्रय आरब्ध द्रव्यपरिमाणारम्भकं भवेत्। अत्र अणुपरिमाणम् इत्युक्ते द्यणुकमपि स्वीक्रियते, द्यणुकमपि अणुरेव खलु। अणुद्वयं मिलित्वा अणुद्वयसंयोगेन द्यणुकम् उत्पद्यते खलु। यदि उत्पद्यते चेत् अणुः कथं न कारणं स्यात्? तदैव द्यणुकत्रयं मिलित्वा खलु त्रस्रेणुः त्र्यणुकम् उत्पद्यते, तत् कथं न स्यात् कारणम् इति सन्देहः भवत्येव। तदा उच्यते, तदा स्वम् इत्युक्ते परमाणुपरिमाणं, तदाश्रयः परमाणुः। अत्र वयं द्वणुकपरिमाणमपि वक्तुं शक्यते। परमाणुः तदारब्धम् इत्युक्ते परमाणुजन्यं भवति, द्रव्यं द्यणुकं, तत् जन्यं किं भवति? द्यणुकं भवति। तस्य परिमाणम् अणुपरिमाणं, तस्य आरम्भकम् उत्पादकारणं भवेत्। यदि कदाचित् सम्भाव्यता एवमपि भवति खलु इत्युक्ते तच्च न सम्भवति इति ग्रन्थकारः वदति। किमर्थं न सम्भवति इति वयं पश्यामः। परिमाणस्य स्वसमानजातीय उत्कृष्टपरिमाणजनकत्वनियमात् महदारब्धस्य महत्तरत्ववत् अणुजन्यस्य अणुतरत्वप्रसङ्गात् इत्युक्तम्। परिमाणस्य समानजातीयम् अपेक्षते। यदि कपाले घटः, कपालः कारणं घटस्य इति वदामः, कपालः दृश्यते, तत्र कपालात् घटः
तत्र उत्पद्यते तत्र घटकपालयोर्मध्ये समानजातीयता वर्तते तदैव यदि कारणता स्यात् चेत् स्वसमानजातीयत्वमपि तत्र वर्तितव्यं तदैव उत्कृष्टपरिमाणजनकत्वनियमात् उत्कृष्टत्वमपि यद् उत्पद्यते तस्य उत्कृष्टत्वमपि तत्र वर्तितव्यम् इति नियमः तत्र परिमाणस्य स्वसमानजातिः भवेत् यदा यत् परिमाणेन यदा अन्यत् परिमाणं यदा अवयवपरिमाणेन यदा अवयवी जन्यते अवयवीपरिमाणं जन्यते तत् परिमाणं स्वस्य उत्कृष्टतरं भवेत् उत्कृष्टं भवेत् स्वसमानजातीयमपि भवेत् इति नियमः वर्तते अतः तादृशनियमात् महदारब्धस्य यदि महता आरब्धं वर्तते महत् तदा तस्य महत्तरत्ववत् तदन्यत् किञ्चित् महत्तरं भवेत् तदैव यदि अणुना जायते इत्युक्तं चेत् अणुजन्यं किं भवेत् महत्तरम् इत्युक्ते वयं वदामः महत् महत्तरं महत्तमम् उत्कृष्टम् इत्युक्ते एवं वयं वदामः महदस्ति तेन उत्कृष्टं महत्तरं तेन अपि उत्कृष्टं महत्तमम् इति वदामः तदैव अणोः उत्कृष्टम् अणुतरम् अणुतरात् उत्कृष्टम् अणुतमम् इति खलु वदामः वयं तत्र यद्यपि उत्कृष्टं तदेव भवेत् वयम् अपकृष्टपरिमाणं स्वीकर्तुं शक्यते अणोः परिमाणमेव अस्माभिः न दृश्यते तदा परमाणोः परिमाणमेव न दृश्यते तस्य अणुतरं यावत् भवेत् अणुतमम् इत्युक्ते यावत् भवेत् किञ्चिदपि न स्यात् खलु तत्र प्रत्यक्षस्य विषयः एव न भवेत् यत्र प्रत्यक्षत्वमेव नास्ति सः प्रत्यक्षं जनयितुं कथं समर्थः भवति इति वादः यद् अणुपरिमाणं द्व्यणुकपरिमाणं जनयिष्यति तदा उत्कृष्टमेव जनयिष्यति खलु अणोः द्व्यणुकं किञ्चित् तरमेव भवेत् बृहत्तरमेव भवेत् तदा यतः अणुद्वयसंयोगं तत्र वर्तते उत्कृष्टञ्च उत्कृष्टमेव भवेत् खलु अतः अणुतरमेव इति वदामः उत्कृष्टं खलु अणोः उत्कृष्टं खलु अतः अणुतरमेव वदामः इत्युक्ते अन्वपेक्षया अपकृष्टम् इति यावत् तत् अन्वपेक्षया अपकृष्टमेव भवेत् उत्कृष्टं न भवेत् तस्य उत्कृष्टं किं वदन्ति अणोः उत्कृष्टम् अणुतरं खलु अणुतरम् इत्युक्ते अणुतरम् अणोः स्वल्पं भवेत् परिमाणे अणोरपि स्वल्पं भवेत् अणुतमं तस्य अपि स्वल्पं भवेत् तदेव द्व्यणुकपरिमाणं तु अणुपरिमाणापेक्षया उत्कृष्टं न तु अपकृष्टं वयं चिन्तयामः द्व्यणुकपरिमाणम् उत्कृष्टमेव अपकृष्टं नास्ति अतः न अणुतरं तत्र अत एव तस्य परमाणुपरिमाणं न कारणम् अतः तस्य परमाणोः द्व्यणुकस्य परमाणुपरिमाणं कदापि न कारणम् इति तत्र उक्तम् आसीत् ग्रन्थकारेण उक्तम् आसीत् एवं परममहत्परिमाणम् अतीन्द्रियसामान्यं विशेषाश्च बोध्याः एवमेव यदि अणुपरिमाणस्य कारणता नास्ति तदा अणुपरिमाणता यदि कारणता नास्ति चेत् परमाद्यणुके त्रिणुके च कारणं किं भवेत् इति चिन्तयामः इत्युक्ते वदामि यदा परमाणुज्ञाने परमाणुत्वं कारणं न भवेत् यदि घटज्ञाने तदा वयं घटज्ञाने परमाणुत्वं कारणं न घटत्वं कारणं भवेत् यावत् घटस्य ज्ञानं तत्र जनयति तदेव वदामः चेत् परमाणुज्ञाने परमाणुत्वं तत्र कारणं न भवति परमाणुज्ञानमेव इति कारणरूपेण स्वीक्रियते तदैव द्व्यणुकस्यापि यदि कारणं परमाणुः द्व्यणुकम् एतत् तयोः कारणं किं भवेत् इत्युक्ते तेषां द्व्यणुकस्य परमाणोः ज्ञानं कारणं त्रिणुकस्य द्व्यणुकस्य ज्ञानं कारणम् इति वक्तुं शक्यते तदैव विशेषः परममहत्परिमाणम् एवमेव परममहत्परिमाणम् इत्युक्ते आकाशकाल दिक् आत्मा एतत् सर्वेषु वर्तते खलु मनः अपि अणुपरिमाणमेव भवेत् अन्यत् सर्वमपि महत्परिमाणम् अस्ति खलु आकाशादारभ्य महत्परिमाणस्यापि तस्यापि यदि सः कारणं कथं न भवेत् इत्युक्ते
तस्यापि उत्कृष्टं कथं जनयेत् तत्तु सर्वत्र व्याप्यः एव खलु सर्वत्र तस्यापि उत्कृष्टं जनयितुं शक्यते वा इत्युक्ते तदैव नास्ति तेषां प्रत्यक्षमपि कथं भवति प्रत्यक्षं वर्तते वा इत्युक्ते नास्ति परममहत् परिमाणम् अतीन्द्रियसामान्यं यत् परमाणुः वर्तते अतीन्द्रियसामान्यं वर्तते तदैव विशेषः अपि बोध्यः कथं विशेषे कारणत्वं नास्ति विशेषे तु कारणं भवेत् परमाणुः परमाणुअन्तरं भिन्नः विशेषात् एवमेव खलु विशेषः परमाणुषु अन्तरं भेदं व्यावर्तयति खलु तत्र व्याप्यते चेत् तदा किमर्थं न कारणम् इति अस्माकं सन्देहः ग्रन्थकारः भवति ज्ञायमानं सामान्यं ज्ञानमानं लिङ्गो अनुमितो न अनुमितो यदि अनुमितिना साधयितुं शक्यते चेत् अनुमितो ज्ञायमानं लिङ्गं कदापि अनुमितो कारणं नास्ति यदि पर्वतः वनिमान् धूमात् हेतोः लिङ्गादेव खलु वयम् अनुमानं कुर्मः कथं वदति ग्रन्थकारः इत्युक्ते न तत्र धूमः कारणं नास्ति धूमज्ञानमेव कारणम् यदा घटविषये घटज्ञानं कारणं धूमविषये धूमज्ञानं कारणं तदेव तेषां कारणं ज्ञानमेव कारणम् इति ग्रन्थकारः वदति इदमपि योगिप्रत्यक्षे विषयस्य न कारणत्वं यदि प्रत्यक्षं विषयस्य कारणं वर्तते खलु यदि प्रत्यक्षं भवेत् चेत् सन्निकर्षेण वा प्रत्यक्षं भवेत् इति चेत् तत्र विषयः वर्तते न खलु विषयस्य कारणत्वं तर्हि योगिप्रत्यक्षे परममहत्परिमाणं कारणं कथं न भवेत् भवितुम् अर्हति खलु कथं न भवेत् इति शङ्का वर्तते तदा योगिप्रत्यक्षे विषयस्य कारणता नास्ति इति वदति किमर्थम् इत्युक्ते अतीन्द्रियसामान्यं सामान्यलक्षणाप्रत्यासत्य अलौकिकप्रत्यक्षे कारणं यतः सन्निकर्षेण न योगिप्रत्यक्षं सन्निकर्षेण न जायते सः तु चक्षुषा किञ्चिदपि न दृश्यते मनोगतं किञ्चित् तस्य ज्ञानं तत्र भवेत् तदेव तत्र सन्निकर्षः प्रत्यासति इत्युक्ते सन्निकर्षः कदापि न कारणं विषयमपि न कारणं विषयस्य न कारणत्वं विषयं दृष्ट्वा स न वदति अतः योगिप्रत्यक्षे विषयस्य न कारणत्वं यदि योगिप्रत्यक्षे विषयस्य कारणत्वम् अङ्गीक्रियते यदि वयं वदामः किमर्थं न कारणं योगिप्रत्यक्षे विषयं भवेत् चेदेव खलु आगच्छति तद्विषये तस्य चिन्ता तस्य ज्ञानम् इत्युक्ते तदा अतीतविषयस्य इदानीम् असत्वात् यतः अतीतविषयमपि वक्तुं शक्यते अनागतविषयमपि वक्तुं शक्यते योगी तस्य सामर्थ्यम् अस्ति तपसा वक्तुं शक्यते तेषु अनागतं वा अतीतं वा इदानीं वर्तते वा इदानीं तु सन्निकर्षः कथं भवितुम् अर्हति इदानीम् असत्वात् तादृश अतीतादिविषयकप्रत्यक्ष अनुपत्तिः योगिनां भवेत् तदा तत्र न भवेत् यदि सन्निकर्षः एव कारणम् इति वदामः या विषयः एव सन्निकर्षः अपि न कारणं विषयः एव कारणं यदि विषयः नास्ति चेत् सन्निकर्षः कथं भवेत् अतः सन्निकर्षं वयं त्यजामः वयं विषयमेव स्वीकुर्मः यदि विषयं नास्ति चेत् विषयः कारणं भवेत् वा कथं योगिनः प्रत्यक्षं भवति योगिप्रत्यक्षे कारणं किं वदामः इत्युक्ते यदि योगिप्रत्यक्षे विषयस्य कारणं यदि वदामः तद्विषयं तत्र वर्तते तदा अनागतविषयम् अद्य नास्ति अतीतविषयमपि अद्य नास्ति तदा योगिप्रत्यक्षः न स्यात् खलु एवं वदामः चेत् विषयस्य कारणमिति वदामः चेत् अतः योगिप्रत्यक्षः योगिप्रत्यक्षे विषयस्य कारणत्वं न स्वीक्रियते नैयायिकैः न्यायमानं सामान्यं न प्रत्याशक्तिः इति उक्तं न्यायमानं सामान्यं तदेव परममहत्परिमाणेषु उक्तं खलु इदानीम् आगच्छति न्यायमानं सामान्यं न प्रत्याशक्तिः वर्तमानकालीनं यज्ञानं तादृशज्ञानविषयीभूतं सामान्यं न्यायमानं सामान्यम् इति उच्यते वर्तमाने यद् ज्ञानं वर्तते तद्विषयीभूतज्ञानमेव सामान्यं न्यायमानसामान्यज्ञानम् इति उच्यते न प्रत्यासक्तिः तत्र न अलौकिकसन्निकर्षः वर्तते यतः न्यायमानसामान्यस्य प्रत्यासक्तित्वं यदि अङ्गीक्रियते तत्र यदि अग्रे वयं पश्यामः विषयः तत्र वर्तते तादृशज्ञानविषयीभूतं सामान्यं वर्तमानकालीनं यज्ञानं यदि ज्ञायमानसामान्यम् इति वदामः
यतः ज्ञायमानसामान्यस्य प्रत्यासत्तित्वं सन्निकर्षत्वं यद् अङ्गीक्रियते अतीत घटाध्यात्मकसामान्यज्ञानादीना अलौकिकप्रत्यक्षं न भवेत् योगिनामपि न भवेत् खलु इति तत्र ग्रन्थकारेण उक्तम्। न्यायमानं लिङ्गं न अनुमितिकारणम् इति अभिप्रायेण उक्तं। यदा उक्तं खलु अस्माकम् तत्र अनुमानः वयं क्रियते किमिति तदा परमाणुः परमाणुमन्त्रभिन्नः विशेषात्। यतः परमाणुषु भेदं व्यावर्तयति खलु विशेषः, अतः एवं साधयामः इति वदामः चेत् लिङ्गस्य अनुमितिकरणत्वं ज्ञायमानं लिङ्गं यद् विद्यमानं लिङ्गम् इत्युक्ते ज्ञायमानम् इत्युक्ते बोध्यमानं लिङ्गम् इत्युक्ते हेतुः अनुमितिकरणं न इति वदति। अनुमितिकरणं कथं न भवति इत्युक्ते लिङ्गस्य अनुमितिकरणत्वं यदि अङ्गीक्रियेत, यदि लिङ्गम् इत्युक्ते यत्र हेतुः इति स्वीकुर्मः, यदि हेतोः अनुमितिकरणत्वं तत्र अङ्गीकुर्मः चेत् तदा अतीतादिलिङ्गेन अनुमिति अनुपपत्तिः स्यात्। यदि अतीतम् अनागतम् आदिन आदिपदेन अनागतमपि स्वीकर्तुं शक्यते। यदि किञ्चित् अनुमानं कुर्मः अनागतविषये वा अतीतविषये वा तत्र लिङ्गम् इदानीं वर्तते वा तत्र न भवेत् खलु, तत्र अनुमितिः न स्यात् खलु, अनुमितेः अनुपपत्तिः स्यात् खलु। अतः ज्ञायमानं लिङ्गं न अनुमितिकारणं किन्तु लिङ्गस्य ज्ञानमेव अनुमितिकारणं। यदा पर्वतः वह्निमान् धूमात् इत्युक्ते तत्र धूमः न कारणं, धूमस्य ज्ञानमेव। इदानीमेव पर्वतः वह्निमान् धूमात् इति इदानीं धूमं दृष्ट्वा एव वदति इति नास्ति। यदि पूर्वमपि दृष्टं स्यात् तदापि वक्तुं शक्यते पर्वतः भूमवान् धूमात्। एवमेव अनुमानं क्रियते खलु, महानसवह्निं दृष्ट्वा एव खलु वह्निधूमयोः साहचर्यं दृष्ट्वा एव खलु पर्वतः वह्निमान् धूमात् इति वदामः। अतः तत्र अनुमितिः यदि प्राप्तव्यं चेत् तत्र लिङ्गं न कारणं भवेत्, लिङ्गस्य धूमस्य कारणमेव लिङ्गस्य ज्ञानं, लिङ्गं न कारणं लिङ्गस्य ज्ञानमेव तत्र अनुमितेः कारणं भवति इति। तदेव यदि परममहत्परिमाणस्यापि कारणता नास्ति। परममहत्परिमाणता कुत्र वर्तते? आकाश काल दिक् आत्मा। मनः तु अणुपरिमाणः, या मध्यमपरिमाणः इति क्वचित् स्वीक्रियते। काल आकाश काल दिक् आत्मा इति वर्तते खलु। तत्र किं वदन्ति आकाशस्य कारणता वर्तते खलु, आकाशस्य कारणं नास्ति यदि कथं वक्तुं शक्यते भवद्भिः? यदा शब्दप्रत्यक्षः भवति चेत् तत्र शब्दप्रत्यक्षे समानाधिकरण्यसम्बन्धेन आकाशगत परममहत्परिमाणस्य कारणं वर्तते खलु। अतः एव आकाशादेः इति न उक्तं ग्रन्थकारेण, कालादेः इति उक्तं। तदेव आत्मनः परममहत्परिमाणं किमर्थं कारणं नास्ति इति उच्यते? यदा आत्ममनस्संयोगे आत्मनः परममहत्परिमाणं कारणं खलु, आत्मनः प्रत्यक्षे आत्ममनस्संयोगः कारणं भवितुमर्हति खलु। अतः आत्ममानसप्रत्यक्षे आत्मपरममहत्वस्य कारणत्वात् महत्परिमाणं कालादेः एव भवति। अत्र परममहत्परिमाणं किं वदति? कालादेः, कालदिशः वर्तन्ते। तत्र आत्मनिष्ठपरिमाणपरममहत्परिमाणं विहाय आत्मा आकाश, यत्र आकाशः नोक्तम् आकाशमपि स्वीकर्तुं शक्यते। आकाशनिष्ठम् आत्मनिष्ठं परममहत्परिमाणं विहाय कालादेः इत्युक्ते कालस्य दिशस्य द्वयमेव वर्तते खलु तत्र। अतः परममहत्परिमाणम् अकारणं, कस्यापि कारणं नास्ति इति उक्तं। तदा केचन वदन्ति तस्यापि न कारणत्वम् इत्याचार्याणाम् आशयः इति। अन्ये किं वदन्ति? तस्यापि आत्ममानसप्रत्यक्षे कारणम् इत्यस्यापि आचार्याः इत्युक्ते वर्धमान उपाध्यायाः ते कारणं न कारणत्वम् इति तत्र वदन्ति। आत्ममानसप्रत्यक्षे अपि कारणं न वदन्ति महत्परिमाणम् इति अन्ये वदन्ति। तदा विश्वनाथपञ्चाननैः एवम् उक्तं, तन्न एवं नास्ति। आचार्याणाम् आशयः एवं नास्ति। ज्ञानातिरिक्तं प्रति एव अकारणतया आचार्यैः उक्तम्। ज्ञान अतिरिक्तं प्रति एव, आत्ममानसप्रत्यक्षं प्रति न उक्तम् आचार्याणां, ज्ञान अतिरिक्तमेव। यतः कारणत्वं च ज्ञातृधर्मेतरकार्यापेक्षया इति आचार्याणां भाष्यं वर्तते।
कारणत्वं च ज्ञातृधर्म इतरकार्यापेक्षया ज्ञातृधर्माः ज्ञानादयः भवन्ति अतः ज्ञानादीनाम् अतिरिक्तकार्यनिरूपितकारणत्वं पारिमाण्डल्यभिन्नानां साधनीयं तदेव ज्ञानादिकारणता अपेक्षया यदन्यत् वर्तते तत्र कारणता नास्ति ज्ञानादिषु च कारणता वर्तते प्रत्यक्षस्य तु कारणता वर्तते एव इति आचार्याणाम् अभिप्रायः इति विश्वनाथपञ्चाननैः उक्तम् आसीत् एवं पारिमाण्डल्यादीनां पारिमाण्डल्यं परमाणूनां परममहत्परिमाणानां तदेव सामान्य अतीन्द्रियाणां विशेषाणां च तत्र कारणत्वं नास्ति कारणत्वं नास्ति चेत् किम् इत्युक्ते अस्माभिः दृष्टमेव वर्तते यदि परमाणुः कारणं नास्ति द्यणुकं कारणं नास्ति कदा सृष्टिः उत्पद्यते इति शङ्का भवेत् परमाणुगत द्यणुकगत संख्या परमाणुद्वयस्य संयोगः खलु द्यणुकः तत्संख्या तदैव त्र्यणुकगतसंख्या तदा द्यणुकत्रयं मिलित्वा एव खलु त्र्यणुकं भवति तत्संख्या एव तत्र कारणं संख्यायाः कारणेनैव तत्र प्रत्यक्षता वर्तते महत्परिमाणत्वं वर्तते इति वदन्ति धन्यवादाः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् श्रीगुरुभ्यो नमो नमः।